निष्ठ प्रकारता निरूपित विशेष्यता व्याप्तो अस्ति एवं धूमनिष्ठ विशेष्यता निरूपित प्रकारता व्याप्तो अस्ति। अतः व्याप्ति निष्ठ प्रकारता निरूपकत्वं वन्यव्याप्ति धूमवानाय पर्वत इत्यत्र अस्ति। एवं पक्षे धूमस्य सम्बन्धः अस्ति। अतः पक्ष संबंध निष्ठ विषयता निरूपकत्वम् अस्ति। अतः लक्षण समन्वयः भवति। सर्वत्र प्रकारता निरूपणावसरे प्रकारतायाः निरूपणं तदैव भवति किन्निरूपित प्रकारतायाः बन्धौ प्रकारता अस्ति इत्युक्तौ कुत्र प्रकारता नास्ति अत्र प्रकारता किन्निरूपित बन्धविशेष्य व्याप्तिनिष्ठ विशेषता निरूपित प्रकारता बन्धौ अस्ति। एवं तथा लक्षणं सम्पन्नं व्याप्ति प्रकारकं पक्ष संबंध विशेषकं ज्ञानं परामर्शः। तत्र कर्मधारय समाजे समस्यमान पदार्थ अभेद संसर्ग इति न्यायात् व्याप्ति प्रकारका भिन्नं पक्ष संबंध विषयकं यज्ञानं तज्ञानं परामर्शः। एवं एतादृश लक्षणे कृते सति तत्र धूमो वन्यव्याप्यः आलकवान् पर्वत इति समूहालम्बनात्मक ज्ञाने अतिव्याप्ते जायते। यतो हि धूमो वन्यव्याप्यः इत्यत्र अन्यं प्रति कश्चन प्रश्नः वक्तारं प्रति नास्ति। कर्मधारे समासे समस्यमानयोरभेद सम्बन्धेन अन्वयति नियमः। अत्र कश्चन प्रसिद्धे कश्चन लोके प्रसिद्धः कश्चन शब्दः विद्यते अभिन्न निमित्तोपादानम् इति। ब्रह्म अभिन्न निमित्तोपादानम् ब्रह्म अभिन्न निमित्तोपादानम् इत्यत्र समासः कथं वक्तव्यः? निमित्तं च तद् उपादानम् इति निमित्तोपादानम् अभिन्नं च समासः कृतः। एवञ्च निमित्तोपादानयोः अभेदान्वयः सिद्धः। अनन्तरम् अभिन्नमिति विशेषणं किं करिष्यति? तत्र कर्मधारय समासेन यः अभेदः लभ्यते तत्र भेदप्रविष्टो भवति। भेदप्रविष्टः भेदः भवति। आं समीचीनं। भेदसहिष्णुः भवति। आं अभेदशब्देन यः भेदः उच्यते स भेदासहिष्णुः भवति। एवञ्च समासबलप्रतीतभेदापेक्षया विलक्षणभेदं वक्तुं विशेषणं ददाति। अतः अभिन्ननिमित्तोपादानम् इत्यत्र अत्यन्तम् अत्र भेद एव कश्चन नास्ति, एक एव पदार्थः। यन्निमित्तं तदेव उपादानं। यन्निमित्तं तदेव उपादानं। यन्निमित्तमिति निमित्तत्व उपादानत्वेपि वस्तुतः निमित्तत्वेन उपादानत्वेन भेदः वक्तुं शक्यते। तत्र निमित्तत्व उपादानत्वेपि यत्र कल्पिते भवतः तत्र निमित्तत्वेनापि भेदः नास्ति एव। एवं लक्षणं सम्पन्नम् अस्माकं व्याप्ति प्रकारका भिन्नं पक्ष संबंध विषयकं यज्ञानं तस्ज्ञानं परामर्शः। एतादृशे लक्षणे कृते सति तत्र धूमो वन्यव्याप्यः आलकवान् पर्वत इति समूहालम्बनात्मक ज्ञाने अतिव्याप्ते जायते। तत्र धूमो वन्यव्याप्यः इत्यत्र धूमे व्याप्तिः प्रकारः एवं आलकवान् पर्वत इत्यत्र पर्वते आलकः प्रकारः एवं व्याप्तिनिष्ठ प्रकारता निरूपकत्वं ज्ञानं धूमो वन्यव्याप्यः इत्यत्र अस्ति। एवं आलोकः पर्वते अस्ति। अतः पक्षसम्बन्धविषयकं ज्ञानमपि अस्ति। अतः व्याप्तिनिष्ठ प्रकारता निरूपकत्वम् अपि अस्ति। एवं पक्षसम्बन्धनिष्ठ विषयता निरूपकत्वम् अपि अस्ति, ज्ञानत्वम् अपि अस्ति। अतः समूहालम्बनात्मकज्ञाने अतिव्याप्तिः जायते। तत्र अतिव्याप्तिवारणाय कश्चित् परिष्कारः विधीयते। परिष्कृतं स्वरूपं च यथा पक्षनिष्ठ विशेषता निरूपिताया हेतुनिष्ठ प्रकारता तादृश प्रकारता निरूपिताय व्याप्तिनिष्ठ प्रकारता तत्साली निर्णयः परामर्शः। एवं एतादृशे लक्षणे कृते सति
धूमवन्यव्याप्यः आलोकवान् पर्वत इत्यत्र व्याप्तिर्नैव जायते कथं तत्र पक्षनिष्ठविशेषता अर्थात् पर्वतनिष्ठविशेषता तादृशविशेषता निरूपिता प्रकारता आलोकनिष्ठप्रकारता तादृश आलोकनिष्ठप्रकारता निरूपिता धूमनिष्ठप्रकारता नास्ति अतः अत्र अतिव्याप्तिर्न भवति एवं च वन्यव्याप्यधूमानाय पर्वत इत्यत्र समन्वयते तत्र पक्षनिष्ठविशेषता अर्थात् धूमनिष्ठविशेषता तादृशधूमनिष्ठविशेषता पक्षनिष्ठ विशेषता अर्थात पर्वतनिष्ठा विशेषता पर्वतनिष्ठविशेषता तादृशविशेषता निरूपिता प्रकारता तत्र तत्र धूमे अस्ति धूमनिष्ठा प्रकारता धूमनिष्ठप्रकारता एवं धूमनिष्ठप्रकारता निरूपित हेतुनिष्ठप्रकारता तत्र धूमे अस्ति धूमनिष्ठ प्रकारता निरूपिता व्याप्तिनिष्ठप्रकारता तत्र व्याप्तम् अस्ति अतः लक्षणं समन्वितम् अन्तराभासमानयोः अभेदः एवं च अनन्तरं तत्र अनुमितिं प्रति परामर्शस्य कारणत्वं उक्तमस्ति अतः अनुमितिं प्रति परामर्शकारणम् इति सामान्यकार्यकारणभावः तत्र अन्तराभासमा इदानीं धूमे प्रकारता अपि अस्ति विशेषता अपि अस्ति तत्र मतद्वयं निरूपयति अधुना निरूपणाय आरभ्य निरूपणाय प्रवर्तते अधुना निरूपयति एवं तत्र पर्वतो वन्यवान् इति अनुमितिं प्रति वन्यव्याप्यधूमानाय पर्वत इति ज्ञानं इति परामर्शः कारणं तत्र पर्वतो वन्यवान् इत्यत्र पर्वतः उद्देश्यः एवं संयोगसम्बन्धेन वह्निः विधेयः तथा च पर्वतत्वावच्छिन्न पर्वतनिष्ठ उद्देश्यता निरूपित संयोगसम्बन्धावच्छिन्न वह्नित्वावच्छिन्न वह्निनिष्ठ विधेयताकानुविधित्वावच्छिन्नं प्रति परामर्शकारणं तत्र परामर्शस्य स्वरूपं कीदृशं स्यात् तथा उच्यते वह्निव्याप्यधूमानाय पर्वत इति ज्ञानं परामर्शः अत्र वह्निः व्याप्तिः धूमः पर्वतः इति पदार्थाः सन्ति अत्र वह्नौ प्रकारता अस्ति एवं वह्निनिष्ठप्रकारता निरूपितविशेष्यता तत्र व्याप्तो अस्ति एवं धूमनिष्ठविशेष्यता निरूपितप्रकारता व्याप्तो अस्ति एवं पर्वतनिष्ठविशेष्यता निरूपितप्रकारता धूमे अस्ति एवं व्याप्तिनिष्ठप्रकारता निरूपितविशेष्यता धूमे अस्ति इति कृत्वा पण्णु केवलं प्रकारता अस्ति एवं व्याप्तिप्रकारता अपि अस्ति विशेषता अपि अस्ति एवं धूमे विशेषता अपि अस्ति प्रकारता अपि अस्ति एवं पर्वते केवलं विशेषता एव अस्ति तथा च कारणस्य स्वरूपं भवति वह्नित्वावच्छिन्न वह्निनिष्ठप्रकारता निरूपिता या व्याप्तित्वावच्छिन्न व्याप्तिनिष्ठप्रकारता व्याप्तिनिष्ठविशेष्यता तादृशविशेष्यता समानाधिकरणा या प्रकारता तादृशप्रकारता निरूपिता या धूमत्वावच्छिन्न धूमनिष्ठविशेष्यता तादृशविशेष्यता समानाधिकरणा या प्रकारता तादृशप्रकारता निरूपिता या पर्वतत्वावच्छिन्न पर्वतनिष्ठविशेष्यता विशेष्यता तादृशविशेष्यता साध्यनिर्णयः परामर्शः एवं च तत्र व्याप्तिप्रकारता अपि अस्ति विशेषता अपि अस्ति एवं धूमे प्रकारता अपि अस्ति विशेषता अपि अस्ति तत्र जगदीशतर्कालङ्कारमते अन्तराभासमानधर्मयोः अभेदः इति नियम इति उक्ति विषयतयोः अभेदः विषयता द्विधा भवति प्रकारपाक्षविषयता विशेषताख्या विषयता एवञ्च भिन्नयोः विषयतयोः अन्तराभासमानयोः अभेदसम्बन्धेन मया इति जगदीशतर्काकारणं कारणकारणम् एवं वह्निनिष्ठप्रकारता निरूपित व्याप्तिनिष्ठ विशेष्यता एवं धूमनिष्ठ विशेष्यता निरूपित व्याप्तिनिष्ठप्रकारता समानास्तः समाने स्तः अतः जगदीशतर्कालङ्कारमध्ये
कार्यकारणभावस्य स्वरूपं भवति पर्वतत्वावच्छिन्न पर्वतनिष्ठ उद्देश्यता निरूपित सम्यक्सम्बन्धावच्छिन्न वन्यत्वावच्छिन्न वन्यनिष्ठ विधेयताकानुमितित्वावच्छिन्नं प्रति वन्यत्वावच्छिन्न वन्यनिष्ठ प्रकारता निरूपिता या वन्यत्वावच्छिन्न वन्यनिष्ठ प्रकारता निरूपिता या व्यक्तित्वावच्छिन्न व्यक्तिनिष्ठ प्रकारता तादृश प्रकारता निरूपिता या धूमत्वावच्छिन्न धूमनिष्ठ प्रकारता तादृश प्रकारता निरूपिता या पर्वतत्वावच्छिन्न पर्वतनिष्ठ विशेषता तत्साथ निर्णयः कारणम् एवं अन्य प्रकारेण वन्यत्वावच्छिन्न वन्यनिष्ठ प्रकारता निरूपिता या वन्यत्वावच्छिन्न वन्यनिष्ठ प्रकारता निरूपिता या विशेष निर्मिता या व्याप्तित्वावच्छिन्न व्याप्तिनिष्ठ विशेषता एवं तादृश विशेषता निरूपिता या धूमत्वावच्छिन्न धूमनिष्ठ विशेषता तादृश विशेषता निरूपिता या पर्वतत्वावच्छिन्न पर्वतनिष्ठ विशेषता तत्साथ निर्णय कारणम् एवं गदाधराचार्येण मते अन्तराभासमानधर्मयो अवच्छेद्यावच्छेदकनियमः हा च अवच्छेद्यावच्छेदकत्वनियमः इति वा अवच्छेद्यावच्छेदकत्वनियमः एवं तेषां मते कार्यकारणस्य स्वरूपं एतादृशेषु मनसा अस्माभिः सम्यक् ग्राह्यं भवति किम् अवच्छेदकं भवति किम् अवच्छेद्यं भवति केवलम् अवच्छेदन इति शब्द उच्चारणमात्रेण वयं कृतार्थः अत्र भावः सम्यक् अवगम्यते वा किम् अवच्छेदकं भवति अत्र व्याप्तौ व्याप्तिप्रकारः एवं प्रकारता व्याप्तिनिष्ठा प्रकारतावच्छेदकं व्याप्तित्वावच्छिन्ना प्रकारता एवं न अत्र किं वक्तव्यमस्ति साम्प्रतम् अन्यत्रापि अवच्छेद्यावच्छेदभावः वर्तते अत्र कुत्र अवच्छेद्यावच्छेदभावः अधुना सम्प्रति भवतः अत्र धूमे या प्रकारता या विशेषता अस्ति तत्र विशेषतावच्छिन्ना प्रकारतावच्छिन्ना विशेषता प्रकारता अवच्छेदिका विशेषता अवच्छेद्य तथैव विशेषता अवच्छेदिका प्रकारता अवच्छेद्य उभयथापि एवं कार्यकारणस्वरूपं भवति पर्वतत्वावच्छिन्न पर्वतनिष्ठ उद्देश्यता निरूपित सम्यक् सम्बन्धावच्छिन्न वन्यत्वावच्छिन्न वन्यनिष्ठ विधेयताकानुमितित्वावच्छिन्नं प्रति वन्यत्वावच्छिन्न वन्यनिष्ठ प्रकारता निरूपित व्याप्तित्वावच्छिन्न विशेषत्वावच्छिन्न प्रकारता तादृश प्रकारता निरूपिता या धूमत्वावच्छिन्न विशेषत्वावच्छिन्न प्रकारता तादृश प्रकारता निरूपिता या पर्वतत्वावच्छिन्न पर्वतनिष्ठ विशेष्यता तादृश विशेषता साथ निर्णय कारणम् एवं अन्यया रीत्या तत्र वन्यत्वावच्छिन्न वन्यनिष्ठ प्रकारता निरूपित व्याप्तित्वावच्छिन्न प्रकारत्वावच्छिन्न विशेष्यता तादृश विशेष्यता निरूपिता धूमत्वावच्छिन्न विशेषत्वावच्छिन्न प्रकारता तादृश प्रकारता निरूपिता पर्वतत्वावच्छिन्न पर्वतनिष्ठ विशेष्यता तादृश विशेषता साथ निर्णय कारणम् एतावद् भूत्वा मया स्वसाक्षी